ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र कारकप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र तृतीयः पाठः गतपाठः प्रवृत्तः। अस्मिन् तृतीये पाठे तत्र सर्वादौ अस्माभिः प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथम इति एतस्मिन् सूत्रे तत्र परिमाणग्रहणं कुतः कृतं वर्तते इति एतं विचारमादाय विमर्शः कृतः। तत्र ज्ञातः सति प्रातिपदिकार्थे अपि द्रोणादिषु परिमाणार्थाधिक्ये सति अपि प्रथमा विभक्तिः भवतु एतदर्थं परिमाणग्रहणं कृतं, येन द्रोणरूपं यत्परिमाणं तत्परिच्छिन्नो व्रीहिः इति अर्थः अवगतः भवतु इति। ततश्च तत्र सिद्धान्तः पठितः यत् प्रत्ययार्थे परिमाणे प्रकृत्यर्थः अभेदेन संसर्गेण विशेषणं, प्रत्ययार्थस्तु परिच्छेदकभावेन व्रीहौ विशेषणम् इति विवेकः, नाम एवम् अर्थः अत्र ज्ञेयः। तत्र विस्तरेण व्याख्यागताः विचाराः अपि अस्माभिः श्रुताः। तदनन्तरं वचनम् इत्यनेन संख्या गृह्यते। पूर्वाचार्याणां संख्या इत्यस्य एषा संज्ञा भवति, अतः सूत्रे वचनम् इत्यनेन संख्या अस्माभिः अवगन्तव्या भवति इति अपि तत्र पठितम्। एकः, द्वौ, बहवः इत्यत्र क्रमशः सु औजस् एषा प्रथमाविभक्तिः वर्तते। प्रथमाविभक्तेः एकवचनं द्विवचनं बहुवचनं च वर्तते। एकः इत्यत्र सु, द्वौ इत्यत्र औ, बहवः इत्यत्र जस्। वचनग्रहणं कुतः इति चेत् तदर्थम् उक्तम्, इह उक्तार्थत्वात् विभक्तेः अप्राप्तौ वचनम् इत्युक्तं। नाम एकशब्देन एकत्वं, द्विशब्देन द्वित्वं, बहुशब्देन बहुत्वम् इत्यादयः अर्थाः उक्ताः एव खलु भवन्ति इति कृत्वा पुनः एकत्वादीनाम् अर्थानां कथनाय पुनस्तत्र विभक्तिविधानं कर्तव्यं, प्रथमाविभक्तिविधानं कर्तव्यम् इति न भवेत्। यतोहि द्विरुक्तिदोषः खलु। प्रथमया विभक्त्या तत्र एकत्वादि अर्थः यः उच्यते सः उक्तः एव अस्ति खलु। पुनः कुतः प्रथमाविभक्तिः विधेया इति चेत् प्रथमाविभक्तेः विधानमत्र अपेक्षितं, नाम अनुवादपरा एव एषा प्रथमाविभक्तिः भवति। एकत्वम् उक्तमपि एकत्वं पुनः कथयति। कुतः इति चेत् तत्र सा द्विरुक्तिः स्यात्, नाम तथापि प्रकृते पदत्वम् अपेक्षितं, पदसाधुत्वम् अपेक्षितं, न केवला प्रकृतिः प्रयोक्तव्या न वा प्रत्ययः इति यदुच्यते। अपदस्य प्रयोगः दोषाय भवति। एक, द्वि, बहु इति एतेषाम् एव केवलानां प्रयोगः कर्तुं नैव शक्यते। निष्पन्नस्य पदस्य एव प्रकृतिप्रत्यय माध्यमेन, प्रकृतिप्रत्यययोजनेन निष्पन्नं यत् पदं भवति तस्य प्रयोगः एव अत्र अस्माभिः कर्तव्यः भवति। अतः एतदर्थं प्रथमा विभक्तिः अत्र विधीयते इति उक्तम्। ततः सम्बोधने च इति सूत्रं पठितं। प्रातिपदिकार्थे सति सम्बोधनार्थाधिक्ये सत्यपि, नाम प्रातिपदिकार्थत्वम् अस्ति, प्रातिपदिकार्थः प्रातिपदिके विद्यमानः वर्तते, तथापि तत्र सम्बोधनार्थाधिक्यं यदि विवक्षितं भवति तदापि प्रथमा विभक्तिः भवतु इत्येतदर्थमिदं सूत्रं तत्र उक्तम्। तत्र सम्बोधनम् अभिमुखीकृत्य ज्ञापनम् इति सम्बोधनार्थः व्याख्यायां पठितः। किञ्च तत्र साक्षात् पुरतः यः विद्यमानः भवति, यः सिद्धः भवति जनः,
तस्य एव सम्बोधनं युज्यते, यत्तु पुरतः एव नास्ति तस्य सम्बोधनं तु न युज्यते। अत एव हे राजन् सार्वभौमो भव इत्यादिषु तत्र राजन् इत्येतस्य एव पुरतः उपस्थितस्य एव तत्र सम्बोधनत्वं भवति, न तु तत्र सार्वभौम इति शब्दस्यापि इति तत्र उक्तम्। ततः अग्रिमं सूत्रम् अस्माभिः पठितं कारके अधिकारसूत्रं भवति। तत्र तत्प्रयोजको हेतुश्च इति सूत्रात् पूर्वम् अयम् अधिकारः भवति इति तत्र अस्माभिः तत्र उक्तं। तदनन्तरं कर्दुरीप्सिततमं कर्म इति सूत्रम् अस्माभिः पठ्यमानं वर्तते। गतपाठे अस्य सूत्रस्य तत्र पदपरिचयः, पदेषु कः विग्रहः, कः समासः इति सर्वं विचारितं। व्याख्यायामपि तत्र ईप्सिततमम् इत्यत्र आप्लु इति धातुः भवति, क्तप्रत्ययः भवति, ततः नाम ईप्सित ईप्स इति सन्नन्तात् क्तप्रत्ययः भवति, पुनः क्तान्तात् तमप्रत्ययः अतिशायनार्थे भवति, अतिशयार्थे भवति इति एषा सर्वापि व्युत्पत्तिः अत्र अस्माभिः विचारिता। सूत्रस्य अर्थः दृष्टः। यत् कर्तुः क्रियया आप्तुम् इष्टतमं कारकं कर्मसंज्ञं भवति इति। ततः तत्र उदाहरणानि अपि अत्र अस्माभिः द्रष्टव्यानि वर्तन्ते। अस्मिन्नेव क्रमे वयं स्मः। अत्र दलप्रयोजनं, दलपरिष्कारः अथवा सूत्रस्य अर्थः यः उक्तः, तत्र यानि पदानि सन्ति, सूत्रे सन्ति यानि पदानि, सूत्रार्थः च यथा कृतः, तत्र दृश्यमानानां पदानां प्रयोजनं किमर्थं तत्र कर्तृग्रहणं कृतं, किमर्थं तत्र कर्मग्रहणं कृतं, किमर्थं च तत्र नैव किमर्थं तत्र तमग्रहणं कृतम् इत्यादयः विचाराः अत्र करिष्यन्ते। पुनरपि कर्मग्रहणमपि कुतः कृतम् इत्यपि विस्तरेण अग्रे चर्चा करिष्यते। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। तत्रोक्तं कर्तुरीप्सिततमं कर्म, कर्तुरिति तस्य च वर्तमाने इति कर्तरि षष्ठी, नैव सा तु तत्त्वबोधिनी मया पठिता। अस्तु, बालमनोरमायाः पङ्क्तिः पठामि। कर्तुरीप्सितं कारकेत्यनुवृत्तं प्रथमया विवृणम्यते आप्तुम् इष्यमाणम् ईप्सितम् आप्लुव्याप्तौ अस्मात् सन्नन्तात् मतिबुद्धिपूजार्थेभ्यः च इति वर्तमाने क्तः मतिरिच्छा बुद्धेः पृथग्ग्रहणात्। तस्य च वर्तमाने इति कर्तरि षष्ठी अतिशयेन ईप्सितम् ईप्सिततमम् तत्र अग्रे उक्तम् धातुपात्तव्यापाराश्रयः कर्ता केन आप्तुमित्याशङ्कायां कर्तृविशेषणीभूतव्यापारेण इत्यर्थः लभ्यते तत्फलितमाह कर्तुः क्रियया इत्यादिना। तत्प्रत्ययोपात्तं वर्तमानत्वं तु न विवक्षितं तेन कटं करोति कृतवान् इत्यादौ नाव्याप्तिः आप्तिः सम्बन्धः इति एतावन्तः तत्र विषयाः अस्माभिः पठिताः। आप्तिः नाम तत्र सम्बन्धः वर्तते। समीचीनम्। तर्हि अग्रे पठनीयं वर्तते। एतावान् विषयः अस्माभिः गते पाठे चर्चितः। अयं तृतीयः पाठः अस्माकं क्रमे सम्पन्नः। अधुना तावत् अस्य प्रकरणस्य नाम कारकप्रकरणस्यास्य अस्माकं क्रमे चतुर्थः पाठः अग्रे आरब्धो भवति। तत्र उच्यते व्याख्यात्र अग्रे एवञ्च कर्त्रा ततः पूर्वमुक्तं खलु आप्तिः सम्बन्धः तत्र कथयति नाम कः अर्थः अत्र विवक्षितः। एवञ्च कर्त्रा स्वनिष्ठव्यापारप्रयोज्यफलेन नाम कर्तुः यः व्यापारः वर्तते तेन प्रयोज्यं भवति यत् फलं व्यापारप्रयोज्यफलेन सम्बन्धुम्
इष्यमाणं यत् भवति तत् कर्म भवति इति भावः। तद् उदाहरणम् एकं कर्तुं शक्यते। तद् उदाहरणमग्रे कथयन्नपि अस्ति। नाम या पङ्क्तिः अधुना उक्ता तां पङ्क्तिम् उदाहरणमुखेन अग्रे कथयन् अस्ति। किं यथा तण्डुलान् पचति इत्यत्र विक्लित्यनुकूलव्यापारः पचेरर्थः इति। अत्र कर्ता अध्याहर्तुं शक्यः देवदत्तः इत्यादिः कश्चन। एवं खलु देवदत्तः तण्डुलान् पचति इत्यत्र विक्लित्यनुकूलव्यापारः पचेरर्थः। नाम पचधातोः अयम् अर्थः वर्तते। विक्लित्तिः नाम तदेव पाकक्रियाविशेषः। तण्डुलेषु तण्डुलान् यदा वयं तत्र पात्रे संस्थाप्य चुल्लिकायां स्थापयामः, अग्निं प्रज्वालयामः, ततः तण्डुलानां कठोरवस्थातः मृद्वस्था सम्प्राप्तिः यदा जायमाना भवति, मृदुत्वं तत्र प्रविशन् वर्तते, तादृशी सा क्रिया अथवा तादृशी सा अवस्था विक्लित्तिः इत्युच्यते। एवं खलु। अतः अनुकूलः नाम जनकः, विक्लित्तेः जनकः व्यापारः अर्थात् कर्ता, क्षन्तव्यः, व्यापारः अर्थात् क्रिया। पचेरर्थः नाम पचधातोः अर्थः वर्तते। क्व तण्डुलान् पचति इत्यत्र सम्यक् कथयति। विक्लित्तिः नाम का इति कथयन् अस्ति व्याख्याता अपि। तत् पश्यामः। अवयवकत्वात्मकं मृदुविशदत्वं विक्लित्तिः। एवं खलु। नाम तप्त उदक नाम तप्ते उदके तत्र प्रस्वेदनं क्रियते। एवं खलु। क्वथनविशेषः यदा क्रियते ततः प्रशिथिलावयवकत्वात्मकं मृदुविशदत्वं नाम तत्र प्रशैथिल्यं जायते कठोरे बीजरूपे तण्डुले। तस्य तदेव मृदुविशदत्वं, तत्र मृदुत्वम् उत्पन्नं भवति क्रमशः। सा तादृशं तद् मृदुविशदत्वं विक्लित्तिः इत्युच्यते। तदनुकूलव्यापारः नाम तज्जनकः व्यापारः नाम विक्लित्तिजनकः व्यापारः, विक्लित्तिजनकक्रिया इत्यर्थः। नाम विक्लित्तेः उत्पादिका क्रिया तदनुकूलव्यापारः इत्यर्थः। कथयति अधिशयन उदक आसेचन एधोपकर्षणप्रज्वलनादिरूपः, सः व्यापारः एतादृशरूपः वर्तते। नाम तत्र अधिश्रयणं क्रियते, नाम पात्रस्य स्थापनं, तस्य उष्णीकरणं, आसेचनं, तत्र जलादीनां संयोगः, एधोपकर्षणं, काष्ठानां तत्र संयोजनं, प्रज्वालनं, चुल्लिकायाः प्रज्वालनं, इमाः सर्वाः अपि प्रक्रिया अत्र व्यापारपदवाच्य। नाम अस्मिन् प्रसङ्गे तण्डुलान् पचति इति पचधातोः अयम् अर्थः भवति इति। धातोः अर्थद्वयं खलु, फलं व्यापारश्च इति कथयति। इति कारके इत्यादि सूत्रभाष्ये स्पष्टं। इत्यादि सूत्रभाष्येषु नाम अन्येषु अपि सूत्रेषु इदं चर्चितं स्यात्, परन्तु कारके इत्यत्रापि वर्तते। कथयति अत एव फलव्यापारयोर्धातुः इति सिद्धान्तः। एवं खलु। तत्र फलव्यापारयोर्धातुराश्रये तिङः स्मृताः, फले प्रधानं व्यापारस्तिङर्थस्तु विशेषणम् इति खलु उच्यते। कथयति अग्रे तथा च तण्डुल अनधिशयणादिव्यापारेण विक्लेदयति इत्यर्थः इति। एवं खलु इति अस्ति। तण्डुल अधिशयणादिव्यापार तण्डुलान् अनधीति नास्ति क्षन्तव्यः, तण्डुलान् अधिशयणादिव्यापारेण, अधिशयनं नाम तदेव तस्य उष्णीकरणत्वम् इत्यादिकं सर्वं, तादृशव्यापारेण विक्लेदयति, तत्र मृदुत्वम् उत्पादयति इति अर्थः अस्ति। तण्डुलान् पचति, देवदत्तः तण्डुलान् पचति कथयति। तर्हि देवदत्तः तण्डुलान् पचति इत्यत्र देवदत्तः कर्ता, तण्डुलाः कर्मरूपाः, पचति इति क्रिया वर्तते। एवं खलु। देवदत्तः ग्रामं गच्छति इत्यादौ अपि तथैव। कथयति अग्रे अधिशयणादिरूपकर्तृव्यापारप्रयोज्य
विक्लित्तिरूपफलाश्रयत्वात् तण्डुलानां कर्मत्वम्। एवं खलु? तत्र फलाश्रयः भवति कर्म, एवं खलु? व्यापाराश्रयः भवति कर्ता, एवं खलु? अपि च धातोः अर्थद्वयं, फलं व्यापारश्च। फलस्य फलाश्रयः भवति कर्म, एवं खलु? फलं कर्माश्रितं भवति। व्यापाराश्रयः भवति कर्ता, व्यापारः कर्त्राश्रितः भवति, एवं खलु? अतः अयं सर्वोपि अन्तःसम्बन्धः अत्र नूनमेव ज्ञातव्यः, येन अत्र स्पष्टता व्याख्यायाः विषयाणामपि स्यात्। यद्यपि मूले सामान्यं यथा सूत्रार्थः उक्तः, अथवा एतावद्वत्तु वयं सर्वेपि जानीमः, देवदत्तः शालां गच्छति इत्यत्र शाला इति कर्म भवति, देवदत्तः इति कर्ता भवति, गच्छति इति क्रिया भवति। अतः तत्र तन्नाम पदपरिचयः नाम वाक्यसामान्येन एषः कर्ता, एतत् कर्म, एषा क्रिया इति भवति, परन्तु कथं भवति तत्सर्वं युक्त्या ज्ञातव्यं चेत् शास्त्रं प्रति आगन्तव्यं। कथयति अग्रे, अधिश्रयणादिरूपकर्तृव्यापारप्रयोज्य विक्लित्तिरूपफलाश्रयत्वात् तण्डुलानां कर्मत्वम्। अर्थात् अधिश्रयणादिरूपकर्तृव्यापारप्रयोज्यं यद् विक्लित्तिरूपं फलं वर्तते, विक्लित्तिरूपफलाश्रयत्वात्, विक्लित्तिरूपफलाश्रयभूताः के सन्ति? तण्डुलाः वर्तन्ते। तण्डुलाः न सन्ति चेत् विक्लित्तिः जायेत वा? न। अतः विक्लित्तिरूपफलं यद् वर्तते, एवं खलु, तत्फलं तस्य फलस्य आश्रयरूपाः वर्तन्ते तण्डुलाः। अतः तण्डुलानां कर्मत्वं वर्तते, कर्मत्वं भवति। फलाश्रयः कर्म भवति, व्यापाराश्रयः कर्ता भवति इति सिद्धान्तः। एवं खलु? तच्च एतेन उदाहरणेन अस्माभिः अवगन्तुं शक्यते। देवदत्तः तण्डुलान् पचति इत्यादौ। कथयति, ननु कर्तृग्रहणं एवम्। इदानीम् अग्रे दलप्रयोजनानि उच्यमानानि सन्ति। एतावता व्याख्यात्र उदाहरणमुखेन अस्माकं कृते बोधितं। नाम एवं रीत्या अत्र भवन्तः अवगच्छन्ति चेत् बोधः भवति, स्पष्टता जायते इति। कथयति अग्रे, ननु कर्तृग्रहणं व्यर्थं, कर्तुरीप्सिततमं कर्म, एवं खलु सूत्रं कृतं वर्तते। तत्र ईप्सिततमं कर्म इत्येव उच्यताम्। कर्तृग्रहणं कुतः? कथयति, न च व्यापारलाभाय तदिति वाच्यम्। कर्तृग्रहणं यत् कृतं वर्तते तद् व्यापारलाभाय भवति। नाम कर्तुः ग्रहणं क्रियते, अतः कर्ता वाक्ये अस्ति चेत् तर्हि कर्तुः ग्रहणात् आक्षेपात् क्रिया अपि लब्धा भविष्यति। व्यापारो नाम क्रिया, एवं खलु? अतः सूत्रार्थः कृतः खलु, कर्तुः क्रियया आप्तुम् इष्टतमं कारकं कर्मसंज्ञं स्यात् इति। तत्र क्रिया नाम क्रियार्थः, क्रिया नाम व्यापारः, अथवा व्यापारः अर्थात् क्रिया। नाम क्रियार्थस्य लाभाय अथवा व्यापारलाभाय कर्तृग्रहणं कर्तव्यमेव इति न वक्तव्यम् इति कथयति। एवं खलु? तत्र कुतः एवं न कथनीयं? कथयति, केन आप्तुम् इत्याशङ्कायां कारकाधिकारादेव तल्लाभात्। एवं खलु? ईप्सिततमं कर्म, एवं खलु? क्रियया आप्तुम् इत्यर्थः लब्धः खलु? तर्हि आप्तुं नाम केन आप्तुम् इति चेत् क्रियया आप्तुं, क्रियया सम्बन्धुं, स्वनिष्ठव्यापारप्रयोज्यफलेन सम्बन्धुम्, एवं खलु इति अर्थः लभ्यते। अतः कर्तृग्रहणं न क्रियते चेदपि व्यापारार्थः अत्र लभ्यते एव, व्यापारलाभः अत्र भवत्येव। अतः कर्तृग्रहणं कर्तव्यमेव इति नास्ति इति आक्षिप्यते। परन्तु तथा नास्ति भोः, कर्तृग्रहणस्य अत्र प्रयोजनम् अस्ति।
तदेव कथयति इति पृच्छति कर्तुः किमिति नाम अतः एव तत्र प्रश्नं करोति नाम कर्तुः इति कुतः उच्यते तस्य किं प्रयोजनम् अस्ति इति अतः तत्र उच्यते माशेषु अश्वं बध्नाति इति इत्यस्ति इति प्रत्युदाहरणं वर्तते एवं खलु अपि च वयं किं चिन्तयन्तः स्मः कर्तृपदं यदि नास्ति सूत्रे वा न वा तर्हि कर्तृति नास्ति तर्हि सूत्रार्थः अपि कथं स्यात् क्रियया आप्तुम् इष्टं कारकं कर्मसंज्ञं स्यात् तावदेव तर्हि तत्र उच्यते माशेषु अश्वं बध्नाति इति उच्यते व्याख्यातः कथयति माशेषु भक्षणाय प्रवृत्त्युन्मुखम् उदरव्यथाभयात् तद्भक्षणान् निवर्तयितुम् अन्यत्र बध्नाति इत्यर्थः एवं खलु तत्र माशेषु भक्षणाय प्रवृत्त्युन्मुखम् उदरव्यथाभयात् नाम माशेषु माषाणां भक्षणं कर्तव्यम् इत्येतदर्थं प्रवृत्त्युन्मुखः वर्तते यः कश्चन अश्वः नाम एतेन सः इदानीं माषाः तेन भोक्तव्याः अतः किं कथयति माशेषु भक्षणाय प्रवृत्त्युन्मुखं कं प्रवृत्त्युन्मुखम् इति कस्य विशेषणं वर्तते अश्वस्य प्रवृत्त्युन्मुखम् अश्वं माशेषु भक्षणाय प्रवृत्त्युन्मुखम् अश्वम् उदरव्यथाभयात् नाम माषान् खादिष्यति कदाचित् तस्य उदरे क्लेशः स्यात् तद्भक्षणान् निवर्तयितुं नाम तद्भक्षणात् तस्य निवृत्तिः भवतु न खादेत् अयम् अन्यत्र बध्नाति इत्यर्थः नाम अन्यत्र तस्य बन्धनं करोति इति अस्य वाक्यस्य अर्थः भवति एवं खलु कर्तात्र कश्चन अध्याह्रियते देवदत्तः माशेषु अश्वं बध्नाति इति कथयति अत्र माषाणां कर्मनिवृत्त्यर्थं कर्तृग्रहणमिति भावः इति एवं खलु नाम माषाः ये वर्तन्ते ते कर्मरूपाः न वर्तन्ते ते तु अधिकरणत्वेन तत्र सप्तमी श्रूयमाणा अस्ति खलु अतः अत्र माषाः ये वर्तन्ते तेषां कर्मत्वं प्राप्तं न भवतु इत्येतदर्थं कर्तृग्रहणं सूत्रे कृतं वर्तते कथयति कर्तृग्रहणे तु नोक्तदोषः इत्याह कर्मण ईप्सिताः माषाः न तु कर्तुरिति कर्मणः ईप्सिताः माषाः न तु कर्तुः नाम अत्र माषाः ये सन्ति ते कस्य ईप्सिताः वर्तन्ते ते कर्मणः ईप्सिताः वर्तन्ते कर्म किं वर्तते कर्म तत्र अश्वः वर्तते बध्नाति इति क्रिया वर्तते तदेव कथयति अग्रे व्याख्यातः बन्धनकर्मीभूतस्य अश्वस्य एव अत्र माषाः ईप्सिताः न तु बन्धनकर्तुः बन्धनकर्ता देवदत्तादिः कश्चन एवं खलु न तु बन्धनकर्तुः अश्वरक्षणस्य एव तदपेक्षितत्वादित्यर्थः यतोहि बन्धनकर्ता यः वर्तते सः तु अश्वस्य रक्षणम् इच्छति तस्य ईप्सिततमं वर्तते अश्वस्य रक्षणं न तु माषाणां रक्षणं माषाः तस्य ईप्सिताः न वर्तन्ते तस्य ईप्सिताः तु तस्य ईप्सितः वर्तते अश्वः यदि अश्वः विभिन्नानां कार्याणां सम्पादनाय अपेक्षितः खलु तस्य उदरविकारः यदि उत्पन्नः माषभक्षणेन तर्हि कष्टं खलु भविष्यति वा न वा न तु अत्र अयमर्थः ग्राह्यः यत् माषेषु तत्र काष्ठविशेषं संस्थाप्य तत्र बध्नाति भक्षणाय इति अर्थः नास्ति अत्र वा न वा इति एषः अर्थः एतेन व्याख्यातः कृतः वर्तते अत्र केचन विद्वांसः प्रकारान्तरेण अपि अर्थं कुर्वन्ति तत्रापि किञ्चित् अस्माभिः अवधानं कर्तव्यं तद् यद्यपि अत्र नास्ति उक्तं परन्तु तद् उच्यते मया उच्यते कुतः इति चेत्
नाम अर्थान्तरं किमिति चेत् माषेषु अश्वं बध्नाति नाम माषाणां भक्षणाय अश्वान् माषस्य क्षेत्रे यत्र माषाः सन्ति सस्यरूपं प्राप्तवन्तः सन्ति यत्र माषाः तत्र नीत्वा बध्नाति इति अपि अस्य अर्थः क्रियते। तादृशः अर्थः यदि स्वीक्रियते तर्हि अत्र बन्धनक्रियया एवं खलु सम्बन्धुम् इष्यमाणः यः वर्तते सः अस्ति अश्वः न तु माषाः। नाम कर्तुः क्रियया आप्तुम् इष्टतमं नाम कर्तुः यः देवदत्तादिः कर्ता वर्तते तस्य कर्तुः क्रियया नाम का क्रिया क्रियया आप्तुम् इष्टतमं यद् वर्तते यः वर्तते सः अश्वः वर्तते। अतः अश्वस्य कर्मसंज्ञा भवति। देवदत्तः माषान् बन्धुं नेच्छति। माषाः तस्य ईप्सिततमाः न वर्तन्ते। माषाः अश्वस्य ईप्सिततमाः भवितुम् अर्हन्ति। अश्वस्य एव सन्ति तद् कर्मणः ईप्सिताः माषाः न तु कर्तुः ईप्सिततमः तु अश्वः वर्तते बन्धनक्रियया। अस्य उदरपूर्तिः भवतु एषः खादेत् अतः तं तत्र बध्नाति नीत्वा। समीचीनं। माषाः तस्य ईप्सिताः न वर्तन्ते इति कृत्वा तत्र माषाः ईप्सिततमाः न वर्तन्ते इति कृत्वा माषाणां कर्मत्वमपि न भवति। कर्तुः इति ग्रहणं यदि न क्रियेत तर्हि क्रियया आप्तुम् इष्टतमं कारकं सम्बन्धं नाम कर्मसंज्ञं स्यात्। तर्हि सा क्रिया तत्र तस्याः क्रियायाः सम्बन्धः कर्त्रा वा भवतु कर्मणा वा भवतु केनचन वा भवतु। एवं खलु तत्र कर्मणः या क्रिया वर्तते तस्य अपि नाम कर्तृग्रहणं कृतं वर्तते। प्रकृते माषाणामपि कर्मत्वं न स्यात् अश्वस्य एव कर्मत्वं स्यात्। कुतः यतः माषाः ईप्सिततमाः न वर्तन्ते। परन्तु यदि कर्तुः इति न क्रियेत तर्हि अश्वस्य ये ईप्सिततमाः वर्तन्ते माषाः तेषामपि कर्मत्वं स्यात्। यतोहि कर्तुः एव ईप्सिततमत्वं कर्मत्वं भवति इति नियमः न खलु स्थास्यति। तर्हि नियमः स्थास्यति ईप्सिततमं यत् किमपि वर्तते तस्य कर्मसंज्ञा भवति। तर्हि कर्म अत्र यद् वर्तते अश्वः तस्य ईप्सिततमाः के माषाः वर्तन्ते। अतः कर्मणः ईप्सिततमानां माषाणामपि कर्मसंज्ञा स्यात् यदि कर्तृग्रहणं न क्रियेत इति भावः। तथा चेत् माषाणामपि कर्मत्वं स्यात्। तथा चेत् देवदत्तः माषान् अश्वं बध्नाति इति अनिष्टं रूपं स्यात् इति एवमपि प्रकारान्तरेण अत्र व्याख्यानं कुर्वन्ति। अतः द्विविधम् अपि व्याख्यानम् अत्र उक्तम्। अत्र व्याख्यात्रा कथं व्याख्यानं क्रियमाणमस्ति तदपि द्रष्टुं शक्यते। तत्र किञ्चित् द्राविडप्राणायामः अधिकः अस्ति। एतादृशं दीर्घम् अर्थं स्वीकृत्य अध्याहारविशेषेण तत्र सः अर्थः साधनीयः भवति। एवं खलु। पुनश्च सप्तम्या तत्र माषेषु अश्वं बध्नाति माषेषु नाम तत्र माषेभ्यः वारयित्वा अन्यत्र अश्वस्य बन्धनं करोति इति अर्थः कथं सप्तम्या लभ्यते इत्यपि द्रष्टव्यं। नाम माषेषु अश्वः वर्तते तत्र गत्वा अश्वं स्वीकृत्य अन्यत्र बध्नाति कम् अश्वम् इति एवम् अध्याहारद्वारा अत्र अर्थपुष्टिः कर्तव्या स्यात् यः अर्थः व्याख्यात्रा उक्तः वर्तते। अतः मया सरलतार्थम् उभयविधौ अपि अर्थः भवतां पुरतः स्थापितः। उद्देश्यं तु अस्ति प्रत्युदाहरणस्य अस्य अवगमनं कुर्वन्तः वयं कर्तृग्रहणस्य प्रयोजनं साधयेम। एवं खलु इति अस्ति कश्चन विशेषः अत्र। समीचीनम्। एतदर्थं प्रकृते कर्तृग्रहणं कृतं वर्तते। एवं खलु यत् कर्मादीनाम् ईप्सितस्यापि माषादिकस्य तत्र कर्मसंज्ञा यथा न स्यात् तदर्थं कर्तृग्रहणं कृतं। कर्तृग्रहणे कृते सति तु कर्तुः यद् ईप्सिततमं वर्तते क्रिया तस्यैव कर्मत्वं भवति
देवदत्तः तण्डुलान् पचति अथवा देवदत्तः माहेश्वरं बध्नाति इत्यादिषु तण्डुलमाशादीनामेव कर्मत्वं भवति, न तु कारकान्तरेण ईप्सिततमस्यापि कर्मत्वं भवति इति भावः। यथा अश्वः अत्र कारकान्तरं कर्मत्वं भजते, तेन ईप्सिततमस्यापि तत्र कर्मत्वं न भवति कर्तृग्रहणसामर्थ्यात्। कृते तु अकृते तु कर्तृग्रहणे सन्ति दोषाः, इष्टानि रूपाणि न लभ्येरन् माषान् अश्वं बध्नाति इति अनिष्टं रूपं स्यात्, तन्मा भूते तदर्थं तत्र कर्तृग्रहणं कृतं वर्तते इति भावः। सम्यक्। इदानीम् अग्रे अत्र उच्यते तमप्ग्रहणं किमिति। मूलपृष्ठं खलु। तमप्ग्रहणं किम् इति। पयसा ओदनं भुङ्क्ते। व्याख्याता कथयति तमबन्तम् ईप्सिततमम् इत्येतत् किमर्थम् एवं खलु। कर्तुरुद्देश्यं कर्म इत्येव अस्ति इति प्रश्नः। नाम कर्तुः उद्देश्यं कर्म, कर्तुः यदुद्देश्यं वर्तते तदेव कर्म भवतु वा न। ईप्सिततमम् इति, ईप्सित इति शब्दात् पुनः तत्र तमपग्रहणम् अतिशायार्थे कृतं वर्तते, तस्य किं प्रयोजनं? तत्र उत्तरं दीयते। व्याख्याता कथयति पयसा ओदनं भुङ्क्ते इति। पयसा मिश्रम् इत्यर्थः। नाम पयसा मिश्रितम् ओदनं यद्वर्तते तद् भुङ्क्ते। अत्र कर्ता अध्याहर्तुं शक्यः। देवदत्तः पयसा ओदनं भुङ्क्ते कथयति। यद्यप्यत्र भोक्तुः ओदनः एव पयसा मिश्रः उद्देश्यः, आदौ सामान्यतया अस्य प्रत्युदाहरणस्य विषये कथयामि। तत्र देवदत्तः यः कर्ता अत्र अस्माभिः अध्याहृत्य चिन्त्यते, देवदत्तः पयसा ओदनं भुङ्क्ते इति वाक्ये, तत्र देवदत्तस्य ओदनः ईप्सिततमः वर्तते। प्राधान्येन सः ओदनं भोक्तुम् इच्छति। पयस्तु नाम, पयः नाम क्षीरं, दुग्धं वा जलम् इत्यपि अर्थः भवति, परन्तु ओदने जलं मिश्रीकृत्य नाम पक्वे तत्र निष्पन्ने ओदने तत्र जलं मिश्रीकृत्य न खादन्ति केऽपि, अतः क्षीरार्थः स्वीक्रियताम्। एवं खलु ओदने पयः मिश्रीकृत्य तादृशम् ओदनं खादति इति भावः। तर्हि अत्र ओदनं रुचिकरं भवतु एतदर्थं तेन तत्र पयः योजितं। वस्तुतः तत्र प्राधान्येन ईप्सितम् अथवा अधिकतया ईप्सिततमत्वम्, अधिकतया ईप्सितः वर्तते ओदनः। सः ओदनः इतोपि रुचियुक्तः भवतु इत्येतदर्थं तत्र पयः योज्यते। अतः ईप्सिततमः ओदनः न तु पयः इति कृत्वा ओदनस्यैव कर्मत्वं भवति, पयसः कर्मत्वं तु न भवति। पयः तु अत्र तत्र करणरूपः भवति, अतः तत्र तृतीया विभक्तिः भवति। पश्यामः, करणरूपः एव प्रतिपाद्यमानः वर्तते वा अग्रे पश्यामः। तत्र तृतीया विभक्तिः अस्ति खलु, अनुक्ते कर्तरि वा कर्मणि वा तृतीया विभक्तिः भवति। कर्ता तु सुतरां नास्ति, करणमेव अत्र वक्तव्यम्। एवं खलु। पयसा मिश्रम् इत्यर्थः, नाम पयसा मिश्रः अथवा मिश्रितः, नाम पयः यत्र मिश्रितं वर्तते तादृशम् ओदनं खादति कथयति। यद्यप्यत्र भोक्तुः ओदन एव पयसा मिश्रः उद्देश्यः, नाम पयसा मिश्रः यः ओदनः वर्तते सः एव भोक्तुः उद्देश्यः वर्तते। कर्तुरुद्देश्यं कर्म इत्येव सूत्रं भवतु, तमपग्रहणं मास्तु इति खलु उच्यते। कथयति न तु पयः, पयः उद्देश्यभूतः नास्ति, नापि केवल ओदनः, केवलः ओदनः अपि उद्देश्यभूतः नास्ति।
यतो यावता तत्र पयः मिश्रितं न भवेत् तावत्पर्यन्तम् ओदनं सः न खादन् अस्ति, सः पयसा मिश्रीकृत्य ओदनं खादन् अस्ति। कथयति न ह्यसौ केवलपयःपानेन तुष्यति नापि केवल उदनेन नाम यः भोक्ता वर्तते देवदत्तादिः पयःपानेन अपि न तुष्यति न च केवल ओदनेन, नाम अत्र पानं नाम तत्र पृथक् पृथक्तया अपि अवगन्तुं शक्यते अत्र अर्थः, नाम व्याख्यात्रा अत्र एवं गृहीतं वर्तते। आदौ सः ओदनं खादति, तदनन्तरं पयः पिबति, पुनः ओदनं खादति, पुनः पयः पिबति, पुनः ओदनं खादति, पुनः पयः पिबति, एवं खलु। अतः तस्य उभयमपि यद्यपि वस्तुतः, परन्तु उदाहरणं यदि पश्यामः पयसा मिश्रम् इति, तर्हि तु पयसि नाम ओदने मिश्रीकृत्य खादन् अस्ति सः इति खलु वक्तव्यं वा। कथयति तथापि यदा भुक्तवान् एव भोजनलिप्सया पुनः ओदनभोजने प्रवर्तते, नाम भुक्तवान् अस्ति तथापि भोजनलिप्सा अस्ति, इतोपि भोक्तव्यं, मनः न तृप्तं, शरीरं तृप्तं मनः न तृप्तं, पुनः ओदनभोजने प्रवर्तते, तदेदं प्रत्युदाहरणम्, एवं खलु। तादृशसमये इदं प्रत्युदाहरणम् अवगन्तव्यं, यद्यपि तस्य इष्टं पयः अपि वर्तते ओदनः अपि वर्तते, परन्तु भुक्तवान्, परन्तु कथञ्चित् अन्तः इतोपि भवेत्, इतोपि पूरणीयं भोजनम् अथवा आहारः इतोपि पूरणीयः, साक्षात् ओदनः एवं तु भोक्तुं न शक्यते, अत्र रुचिः भवति इति कृत्वा अस्तु पयसा मिश्रीकृत्य खादामि इति एतादृशी स्थितिः यदा भवति तदा इदम् उदाहरणं युज्यते इति भावः। कथयति यद्यपि पयः एव उद्देश्यं भुजिक्रियां भवति, भुजिक्रियां प्रति, तथापि भुजिक्रिया कर्मीभूतम् ओदनं प्रति मिश्रणसाधनतया गुणत्वेन एव तदुद्देश्यं न तु भोज्यत्वेन इति इदानीम् उद्ग्रन्थस्थाः केचन विचाराः उच्यमानाः वर्तन्ते। उद्देश्यं कथयति नाम पयः एव भुजिक्रियां प्रति उद्देश्यं भवति, नाम ओदनः एव न भोक्तुं शक्यते, तत्र पयः अपेक्षितम् एव इति कथयति। तथापि भुजिक्रिया कर्मीभूतम् ओदनं प्रति, नाम भुजिक्रिया कर्मभूतः तु ओदनः वर्तते, तम् ओदनं प्रति मिश्रसाधनतया नाम मिश्रणसाधनतया, नाम मिश्रणाय भूतं भवति पयः, साधनतया गुणत्वेन एव तदुद्देश्यं, नाम मिश्रसाधनतया गुणत्वेन आश्रीयते पयः इति भावः, नाम साधनभूतः करणभूतः एव सः अत्र स्वीक्रियते, अतः तत्र तृतीया विभक्तिः भवति, न तु भोज्यत्वेन, नाम भोज्यत्वेन सः पयः न स्वीक्रियते, करणत्वेनैव स्वीक्रियते इति भावः। कथयति अतस्तत्र पयसः गुणत्वेन ओदनस्य तत्संस्कार्यतया उद्देश्यत्वात् ओदनस्यैव ईप्सिततमत्वं न तु पयसोऽपि, ओदनः एव अत्र ईप्सिततमः वर्तते, पयः नास्ति इति प्रतिपाद्यमानं वर्तते, तस्यापि ओदनः एव ईप्सिततमः, तस्य कस्य कर्तुः वा, कर्तुः एव खलु, पयः तु ओदनस्य ईप्सा न भवति खलु। गुणेषु अस्य नानुरोधः इति भावः, गुणेषु नाम पय आदिषु गुणेषु अस्य अनुरोधः नास्ति, एवं खलु। पश्यामः अग्रे किं कथयन् अस्ति। न च तमग्रहणं किमर्थं, कर्तुरीप्सितं कर्म इत्येवास्तु, कर्तुरीप्सितं कर्म इत्येवास्तु इति वाच्यम्, एवं खलु। नाम एतावता तर्हि तत्र प्राक्तनेन विवेचनेन तत्र तमप् ग्रहणं विनापि पयसः कर्मत्वं वारितं व्याख्यात्रा, मूले तु यद्यपि तथा नास्ति, एवं खलु। अतः युक्त्यन्तरं प्रदर्श्य पुनः अग्रे कथयन् अस्ति, न च तमप् ग्रहणं किमर्थं कर्तुरीप्सितं कर्म इत्येव अस्तु इति वाच्यं, नाम इति न वक्तव्यम्। अग्नेर्माणवकं वारयति इत्यत्र माणवकस्य वारणार्थानामीप्सितः इति अपादानत्वनिवृत्त्यर्थत्वादिति प्रकृतसूत्रभाष्ये स्थितम्, एवं खलु। नाम तमपग्रहणं यद् वर्तते तत्र नाम अग्नेर्माणवकं वारयति इत्यत्र माणवकस्य वारणार्थानामीप्सितः इत्यादौ अपादानत्वनिवृत्त्यर्थत्वात्, नाम माणवकं वारयति
तत्रापि ईप्सितत्वं माणवकस्य वर्तते। तत्र ईप्सितत्वं माणवकस्य वर्तते। अतः ईप्सितत्वं माणवकस्य वर्तते इति कृत्वा माणवकस्यापि अपादानत्वं स्यात् इति वा कथयति। इत्यत्र माणवकस्य वारणार्थानाम् ईप्सितः इति अपादानत्वनिवृत्त्यर्थत्वात् आम् माणवकस्य अपादानत्वं न स्यात् इत्येतदर्थम् अत्र तमपग्रहणं कृतं वर्तते इति विशेषेण इदं अत्र तमपग्रहणस्य प्रयोजनं वर्तते इति प्रकृतसूत्रभाष्ये भाष्यकारेणैव उक्तं वर्तते। कथयति तदेतद् वारणार्थानामीप्सितं सूत्र इति सूत्रव्याख्यावसरे स्फुटीभविष्यति। एवमेव नाम अग्रिमाः एते विचाराः सन्ति, परन्तु तेषां विचाराणां बीजारोपणम् अधुनैव व्याख्याता आरब्धं वर्तते, व्याख्याता आरब्धवान् वर्तते। अतः इतोपि विस्तरेण तु स एषः विचारः अग्रे स्फुटीभविष्यति इति विचारान्तरमपि प्रस्तौति। प्राचीनैस्तु कैश्चित् तमपग्रहणं कृतं। पयसा ओदनं भुङ्क्ते इति ग्रन्थः नाम प्राचीनैस्तु कैश्चित् तमपग्रहणं किं नाम अत्र कौमुद्यं पयसा ओदनं भुङ्क्ते इति ग्रन्थः केवलतमपग्रहणप्रयोजनपरतया व्याख्यातः। ते भाष्यविरुद्धत्वात् उपेक्षयाः। एवम् अत्रत्या या व्याख्या अस्ति सा शेखरानुसारिणी वर्तते। अतः सद्यः यदि अधिकाय भ्रमाय व्याख्यायाः विषयः भवति तर्हि मूले एव बुद्धिः कर्तव्या, तावदेव। परन्तु मूलस्य अभिप्रायः अयं न, नाम तमपग्रहणं पयसाबोधनम् ओदनं भुङ्क्ते इत्यादीनां प्रयोगाणां निवृत्त्यर्थं कृतं वर्तते इति नास्ति। वस्तुतः वारणार्थानाम् ईप्सितम् इत्यत्र अग्नेः माणवकं वारयति इत्यत्र माणवकस्यापि अपादानत्वं यथा न स्यात् तदर्थमत्र अत्र तमपग्रहणं कृतं वर्तते इति भाष्यस्य स्वारस्यं वर्तते। परन्तु केचन ये पयसा ओदनं भुङ्क्ते इति अत्र पयः इत्येतस्य कर्मत्वं न भवतु एतदर्थम् एव तमपग्रहणं कृतं वर्तते इति यत् व्याख्यान्ति ते तत् भाष्यविरुद्धं वर्तते। भाष्यविरुद्धत्वात् उपेक्ष्याः केवलतमपग्रहणप्रयोजनपरतया। नाम तदेव पयसा ओदनं भुङ्क्ते इत्यादिषु पयः इत्येतस्य कर्मत्वं यथा न स्यात् तदर्थं तमपग्रहणमत्र कृतं वर्तते इति एतदर्थमेव ये तमपग्रहणं व्याख्यान्ति तत्तु न युज्यते इति। नाम अग्रिमः विषयः अस्ति एषः। इदं सर्वमपि अत्र मूले नोक्तं वर्तते। अतः कदाचित् प्रथमतया एतान् विचारान् यः शृण्वन् भवति पाठकः सः एतादृशे स्थले भ्रान्तः भवति। अतः भवन्तः नाम यदि प्रथमतया अत्र शृण्वन्तः सन्ति तर्हि मूले तदेव पयसा ओदनं भुङ्क्ते, अतः एव सरलतया मया आदौ एव उक्तमासीत् पयसा ओदनं भुङ्क्ते इत्यत्र ओदनः ईप्सिततमः वर्तते, पयः ईप्सिततमं न वर्तते। अतः ओदनस्यैव कर्मत्वं भवति। ईप्सिततमत्वात् ईप्सिततमत्वं पयः तत्र नास्ति, मुख्यं पयः नास्ति। ओदने कथञ्चित् रुचिः जायेत एतदर्थं पयः तत्र प्रयुज्यमानं वर्तते इत्येतदर्थं तत्र तमपग्रहणं कृतं वर्तते इति सरलतया अवगन्तुं शक्यते। समीचीनं। विस्तरेण ज्ञानार्थं तु भाष्यमपि द्रष्टव्यं, शेखरग्रन्थोऽपि द्रष्टव्यः। अत्रत्याः सर्वेपि उक्ताः विषयाः ये सन्ति ते सर्वेपि ग्रन्थान्तरेषु अपि द्रष्टव्याः भवन्ति। तदा पूर्णतया अत्रत्या स्पष्टता भवति इति भावः। समीचीनम्। अग्रे किं कथयति इति पश्यामः। व्याख्याता कथयति ननु अधिशींस्थासां कर्म इत्यतः अनुवृत्तेः इह कर्मग्रहणं व्यर्थम् इत्यतः आह। इदानीम् अग्रिमः आक्षेपः। अत्र कर्मग्रहणं किमर्थं कृतं? सूत्रक्रमे अधिशींस्थासां कर्म इत्यतः कर्म इत्यस्य अनुवर्तनं भवत्येव खलु। कथयति कर्मग्रहणमाधारेति मूले उक्तं खलु। कर्म इत्यनुवृत्तौ पुनः कर्मग्रहणम् आधारनिवृत्त्यर्थम्। अन्यथा गेहं प्रविशतीत्यत्रैव स्यात् इति व्याख्याता कथयति। अधिशीं इत्यत्र हि आधार इत्यनुवर्तते।
अधिशींस्थासां कर्म तत्र आधार इत्यस्य अनुवर्तनं भवति। तत्र वैकुण्ठम् अधिशेते एवं खलु। अधिशींस्थासां कर्म अधितिष्ठते आस् अध्यासते अध्यास्ते एवम् उदाहरणानि भवन्ति खलु। तत्र अग्रे पठिष्यन्ते अस्माभिः अत्रैव। वैकुण्ठम् अधिशेते इति खलु उच्यते। कथयति अधिशीङ् इत्यत्र हि आधार इत्यनुवर्तते इहापि अस्तु आधार इत्यनुवर्तते इहापि तदनुवृत्तिर्मा भूत् इति कर्मग्रहणम् इत्यर्थः। नाम एतत् सूत्रं प्रति अपि आधार इत्यस्य अनुवर्तनं न भवतु। एतदर्थम् अत्र कर्मग्रहणं कृतं वर्तते। इदानीम् इतः अग्रे यः विचारः अस्ति तस्य विचारस्य अवगमनं यदि कर्तव्यं तर्हि किञ्चित् अधिशींस्थासां कर्म इत्यस्य तत्र उदाहरणमेकं द्रष्टव्यम्। आधारोऽधिकरणम् इत्यतः आधारः तत्र अनुवर्तते। अतः तत्र उच्यते अधिपूर्वाणाम् येषां केषां शींस्थासां नाम त्रयः धातवः तत्र वर्तन्ते आधारः कर्म स्यात्। अधिशेते वैकुण्ठं हरिः इति तत्र उदाह्रियते। तर्हि तत्र अधिपूर्वोपसर्गः अध्युपसर्गपूर्वकः यः शीङ् धातुः वर्तते तदर्थः यः व्यापारः तस्य व्यापारस्य आधारभूतः यः भवति वैकुण्ठः तस्य वैकुण्ठस्य कर्मत्वं तेन सूत्रेण प्रतिपाद्यते। नाम कस्यचित् आधारस्य कर्मत्वम् उच्यते अधिशींस्थासां कर्म इत्यनेन। सम्यक्। यदि प्रकृतसूत्रे कर्म इति ग्रहणं न क्रियेत पुनः तर्हि अधिशींस्थासां कर्म इत्यत्र विद्यमानं कर्म तु अनुवर्तेत, परन्तु तत्रापि यस्य अनुवृत्तिः जायमाना वर्तते आधार इत्येतस्य तस्यापि अनुवृत्तिः अत्र भवेत्। नाम अत्रापि तस्य अनुवृत्तिः भवेत्। नाम आधारः अत्रापि लभ्येत। एवं खलु। तर्हि कर्तुः क्रियया आप्तुम् इष्टतमम् आधाराख्यं कारकम् अधिकरणम् आधारोऽधिकरणम् इत्युच्यते खलु। अधिकरणं वस्तुतः कारकं, परन्तु तद् अधिकरणम् आधारः इति भवति। नाम यः आधारः तत् कर्मसंज्ञं सः कर्मसंज्ञः स्यात् इति अर्थः स्यात्। एवं खलु। तदेव उक्तं तदत्र नापेक्षितं। यतोहि सामान्येन चिन्तयन्तु देवदत्तः तदेव पयसा ओदनं भुङ्क्ते इत्येव पश्यन्तु। अथवा देवदत्तः ओदनं पचति अथवा ओदनं भुङ्क्ते इत्यादिषु ओदनः यः वर्तते तस्य कर्मत्वं न स्यात् यदि आधारस्य अत्रापि अनुवर्तनं जातं स्यात्। आधारः इति अनुवृत्त्या यदि अत्रापि लब्धं तर्हि आधार इत्येतस्य नैव आधारस्य एव कर्मत्वं स्यात्। आधारः यः नास्ति देवदत्तः ओदनं भुङ्क्ते इत्यादिषु ओदनः यः आधारभूतः नास्ति तस्य कर्मत्वं तर्हि न स्यात्। तस्य कर्मत्वं यदि न स्यात् तर्हि तत्र द्वितीया विभक्तिः न स्यात्। आधारभूतः यः कश्चन वर्तते तस्यैव कर्मसंज्ञा स्यात् इति अर्थः स्यात्। एवं खलु। तदेव कथयति। अन्यथा गेहं प्रविशति इत्यत्रैव स्यात् इति उक्तं खलु। तत्र व्याख्याता कथयति ननु हरिं भजति इत्यादौ असम्भवादेव तदनुवृत्तिर्न भविष्यति इत्यतः आह हरिं भजति इत्यादिषु तु तत्र भजनक्रियायाः नाम असम्भवादेव तद् अनुवृत्तिर्न भविष्यति। नाम आधार इत्यस्य तत्र असम्भवः अस्ति। नाम हरिः तत्र भजनक्रियायाः आधारः नास्ति, भजनक्रियायाः कर्मरूपः वर्तते। अतः असम्भवादेव तद् अनुवृत्तिर्न भविष्यति। नाम आधारस्य अत्र अनुवृत्तिर्न भविष्यति इत्यतः आह अन्यथा गेहं प्रविशति इत्यत्रैव स्यात्।
हरिं भजति इत्यादौ न स्यात् इति एवकारार्थः। हरिं भजति वा अथवा ओदनं भुङ्क्ते वा इति किमपि स्वीकर्तुं शक्यते। नाम आधारः यः वर्तते तस्यैव कर्मत्वं स्यात्। यथा गेहं प्रविशति, सूक्ष्मः इति विचारः जागरूकतया अवगन्तव्यः। प्रवेशक्रियायाः आधारः गेहः वर्तते। गेहः अर्थात् गृहम्, एवं खलु। तर्हि तत्र नाम यदि आधारः एव कर्मसंज्ञकः स्यात् तर्हि प्रवेशक्रियायाः आधारभूतः यः गेहः वर्तते तस्यैव कर्मत्वं स्यात्। तत्रैव कर्मत्वात् द्वितीया अपि स्यात् वा न वा? यथा वैकुण्ठम् अधिशेते इत्यादिषु तद्वत् तत्र वैकुण्ठस्य आधारः, तत्र अधिशयनक्रियायाः आधारः वैकुण्ठः, वैकुण्ठदेशविशेषः। तत्र एवं खलु, नाम तत्र तस्य कर्मत्वं भवति, अधिशिंसासां कर्म तद्वत् अत्रापि भवेत्। तद् यथा प्रवेशक्रियायाः आधारः गेहः वर्तते, तस्य कर्मत्वं स्यात्, तस्य एव स्यात्। यः आधारभूतः नास्ति, हरिं भजति इत्यादिषु हरिः आधारः नास्ति, अथवा ओदनं भुङ्क्ते इत्यादिषु ओदनः आधारः नास्ति, तस्य कर्मत्वं न स्यात् तर्हि। अतः एतदर्थं नाम आधारस्य कर्मत्वम् आधारस्य एव कर्मत्वं भवतु इति एतादृशः सूत्रार्थः यथा न लब्धः स्यात्, तदर्थम् अत्र कर्म इति ग्रहणं कृतं वर्तते इति भावः। समीचीनम् इति एतावान् कश्चन विशेषः अस्मिन् सूत्रे भवति। अधुना वयम् अग्रे गच्छामः। तत्र कर्मविधायकम् एकं सूत्रं कर्तुरीप्सिततमं कर्म इति अस्माभिः पठितम्। तदनन्तरं तथा युक्तं च अनीप्सितं ततः अकथितं च इति, तदनन्तरं गतिबुद्धिप्रत्यवसानार्थ इति सूत्रम् इति बहवः विशेषाः अत्र अस्माभिः अग्रे पठनीयाः वर्तन्ते। आम्, तत्र अग्रे कथयति। आं, सूत्रमस्ति अग्रे, अधिकारसूत्रं वर्तते। एवं कर्मज्ञातं खलु, इदानीं कर्मणि विभक्तिः का भवति तस्याः विधानमस्ति, तस्याः विधानम् उच्यमानं वर्तते, तदस्माभिः ज्ञेयं वर्तते। कर्मणि विभक्तिः का इति चेत् सूत्रमस्ति अग्रे, आदौ अधिकारसूत्रमिदं पठनीयम्। अनभिहिते इत्यस्ति। अनभिहिते इत्यत्र सप्तमी विभक्तिः वर्तते। न अभिहितम् अनभिहितं तस्मिन् अनभिहिते, समीचीनं, नञ् तत्पुरुषसमासो भवति। सम्यक्। ततः तदेव एकमेव पदमत्र भवति, मूले उच्यते इत्यधिकृत्य, व्याख्याता अपि तत्र कथयन्नस्ति इत्यधिकृत्य इति, द्वितीयादि वक्ष्यते इत्यर्थः। द्वितीया तृतीया चतुर्थी इत्यादयः विभक्तयः वक्ष्यन्ते, अयम् अधिकारः अपेक्षितः, एतदधिकारानुसारमेव इमाः वक्ष्यन्ते द्वितीयादयः इति भावः। अयम् अधिकारः आपादपरिसमाप्तेः भवति। द्वितीयाध्यायस्य तृतीयः खलु अयं पादः, तत्रापि प्रथमम् इदं सूत्रम्। अतः इतः आरभ्य द्वितीयाध्यायस्य अस्य तृतीयस्य पादस्य समाप्तिं यावत् अयमधिकारो भवति अनभिहिते। तत्र अभिहितः भवति उक्तः, एवं खलु। कथम् उक्तः भवति, अथवा उक्तः नाम कथितः, अथवा तत् उक्तत्वं कथं सम्भवति इति सर्वम् अग्रे अस्माभिः पठिष्यते, उदाहरणमुखेन ज्ञास्यते।
तत्र अग्रे उच्यते। आम्, अग्रिमं सूत्रम् आरभ्यते। उदाहरणं पुरस्कृत्य एव तत्र वयम् अभिहितत्वम् अनभिहितत्वम् इत्यादिकं सर्वं ज्ञास्यामः। सूत्रं वर्तते अग्रे कर्मणि द्वितीया इति अस्ति। तत्र कर्मन् इति मूलशब्दः भवति। तस्य मूलशब्दस्य सप्तमी विभक्तेः एकवचनं भवति कर्मणि। द्वितीया इति च प्रथमान्तं पदं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। कथयति अनभिहिते इति अनुवृत्तं व्याचष्टे, नाम तस्य अत्र अनुवृत्तिः भवति, अधिकारसूत्रम् अस्ति। अतः अनुक्ते इति मूले उच्यते खलु, अनुक्ते कर्मणि द्वितीया स्यात् इति। अनुक्तं यत् कर्म तस्मिन् कर्मणि द्वितीया विभक्तिः भवति। तत्र उदाह्रियते हरिं भजति। अत्र सरलतया कथयामः, भक्तः हरिं भजति इति अस्ति। अत्र अभिहितत्वम् अनभिहितत्वं च कथं ज्ञातव्यम् इत्यत्र कश्चन विशेषः भवति। भजति इत्यत्र वर्तमानकालः लट्लकारः तत्र प्रयुज्यते। वर्तमाने लट्, लकाराः सकर्मकेभ्यः कर्तरिकर्मणि, अकर्मकेभ्यः भावे कर्तरि च भवन्ति इति लःकर्मणि चाभावे चाकर्मकेभ्यः इति सूत्रे उच्यते। अत्र भजति इत्यत्र लट् प्रकृते कर्तृर्थे विहितः वर्तते। एवं खलु, कर्तुः अर्थे अत्र लड् विहितः वर्तते। अतः कर्तुः अर्थे लकारः विहितः वर्तते इति कृत्वा कर्ता अत्र उक्तः भवति। नाम येन तत्र व्यापारस्य अथवा क्रियायाः अथवा क्रियायाः इति वक्तुं शक्यते, येन क्रियायाः साक्षात् सम्बन्धः भवति अथवा क्रियया यः अन्वयं साक्षात् भजते सः उक्तः भवति। नाम अत्र लकारः अस्ति खलु, लकारः कर्तृर्थे विहितः वर्तते इति कृत्वा कर्ता उक्तः वर्तते। लकारः प्रकृते कर्मार्थे नोक्तः वर्तते इति कृत्वा कर्म अनुक्तं वर्तते इति भावः। अतः प्रकृते हरिः यः वर्तते कर्म, तस्मिन् अर्थे लकारः न उक्तः वर्तते। यतोहि देवदत्तः हरिं भजति। कः भजति? देवदत्तः वा हरिः वा? देवदत्तः भजति। अतः प्रकृते तत्र क्रियया देवदत्तः उक्तः भवति। यतोहि क्रियायाः कर्ता देवदत्तः वर्तते, न तु हरिः वर्तते। अतः देवदत्तः उक्तः भवति। कर्मणि अत्र लकारः न विहितः वर्तते, अथवा क्रियायाः सम्पादकः अत्र हरिः नास्ति। अतः अत्र हरिः अनुक्तः भवति, असम्बद्धः भवति। क्रियया सम्बन्धः अस्ति तस्य, परन्तु साक्षात् न। एवं खलु, क्रिये नाम अत्र लट् यः लकारः विहितः वर्तते, यद्यपि तत्रापि धात्वर्थः भिन्नः भवति, लकारार्थः भिन्नः भवति इति अस्ति, परन्तु अत्र लकारधातोः समष्टिरूपम् अर्थम् अत्र स्वीकुर्मः, नाम क्रियार्थः अत्र ग्राह्यः। अतः प्रकृते लकारः कर्तरि वर्तते, अतः कर्ता उक्तः वर्तते। लकारः कर्मणि नास्ति इति कृत्वा कर्म अनुक्तं वर्तते। अतः सामान्यतया सरलतया एतं प्रकारं बुद्धौ वयं स्थापयितुं शक्नुमः। यत्र
लकारः कर्तृर्थे उक्तः कर्तृर्थे विहितः भवति तत्र कर्ता उक्तः इति अवगन्तव्यं। यत्र लकारः कर्तृर्थेन विहितः यत्र लकारः कर्मार्थेन विहितः भवति तत्र कर्म अनुक्तं भवति। यत्र कर्मार्थे लकारः विहितः भवति तत्र कर्म उक्तं भवति, कर्ता अनुक्तः भवति। एवं खलु इति एवमेव अन्येषु वाक्येषु अपि अवगन्तुं शक्नुमः। छात्रः शालां गच्छति। कः गच्छति? छात्रः गच्छति। अत्र लकारः कर्तृर्थे विहितः वर्तते, अतः कर्ता उक्तः। शाला इति कर्म वर्तते, कर्मार्थे लकारः न विहितः वर्तते इति कृत्वा कर्म अनुक्तं भवति। अनुक्ते कर्मणि च द्वितीया विभक्तिः भवति। आम्, देवदत्तेन शाला गम्यते इति यदि वाक्यम् उच्यते, अथवा भक्तेन हरिः भज्यते इति यदि उच्यते, तर्हि तु लकारः तत्र कर्मार्थे प्रयुक्तः वर्तते, अतः कर्म तत्र उक्तं भवति, कर्ता अनुक्तः भवति। तत्सर्वमपि ससूत्रं वयम् इतोपि अग्रे पठिष्यामः, व्याख्याने अपि पठिष्यामः। सरलतया अत्र उक्तत्वं नाम अभिहितत्वम् अनभिहितत्वं कथं ज्ञेयम् इत्यस्य कश्चन प्रकारः अत्र उक्तः। इतोपि विस्तरेण अत्र वयम् अग्रिमेषु पाठेषु श्रोष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च कारकप्रकरणस्यास्य अस्माकं क्रमे चतुर्थः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।